ଆଜ୍ଞା ଜୟ ଜଗନ୍ନାଥ। ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ। सुदाजस्य शाखा गुणा प्रवृदा विषया प्रवाह अदच्च मूल्यानि संततानि कर्मानुबन्धीनि मनुष्यलोके नरुपमशय्य तथोपलभ्यते नादं न चालिनं न सम्प्रतिष्ठम् अश्वत्थमेनं सुविरूढमूलं असङ्गशस्त्रेण दृढेन छित्त्वा तत्पदं तत्परिमार्गितव्यं यस्मिन् गतां न निवर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा निर्माणमोहरितसङ्गदोषाध्यात्मं नित्यानिर्मुक्ते सुखदुःखसङ्गे गच्छन्दमूलापदमम्बयन्तः सूर्यन शशाङ्कानि पावकः तदगत्वा निवर्तनातनं मनसस्तानीन्द्रियाणि प्रकृतिं स्थानि करिष्यति नैनं पश्यन्त चेतसः तदादित्यं यतं तेजं जगद्भासयते स्थिरं शीघ्रमसि यदाग्नौ तत्ताजो विद्धि मामकम् हरि बोल हरि हरि बोल हरि हरि बोल। लोकप्रेमाविस्मृतिवर्तं व्ययः ईश्वरः भूरो जानाति पुरुषोत्तमं च सर्वं विभाजन्ति मां सर्वभावेन भारत इति वियतमं शास्त्रम् इदमुक्तं मया